जानकी पञ्चकं मातृके सर्वविश्वैकदात्रीं क्षमां त्वां सुधां शीतलां पुत्रपुत्रीनुतां स्नेहवात्सल्यधारायुतां जानकी तां नमामीश्वरीं मातरं प्रेमदां नूपुरानन्ददां किङ्किणीमेखलां शातुकुम्भागदां हाररत्नाकरां कुण्डलाभूषणां मौलिहीरोज्ज्वलां तां नमामीश्वरीं मातरं प्रेमदां मेघवृन्दालकां मन्दहासप्रभां कान्तिगेहाचनी स्वर्णवर्णाश्रयां रक्तबिम्बाधरां श्रीमुखीं सुन्दरीं तां नमामीश्वरीं मातरं प्रेमदां पद्ममालाधरां पद्मपुष्पारितां पद्मवर्णाम्बरां पाणिपद्माश्रयां पद्मपीठस्थितां पादपद्मावृतां तां नमामीश्वरीं मातरं प्रेमदां भुक्तिमुक्तिप्रदां पुष्टितुष्टिप्रदां ज्ञानविद्याददां पुष्कलानन्ददां शुद्धिदां बुद्धिदां शक्तिदां सिद्धिदां तां नमामीश्वरीं मातरं प्रेमदाम् इति जानकी पञ्चकं सम्पूर्णम्।